तडिल्लेखा तन्वीं तपनशि वैश्वानरमयी निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माडव्यां मृदितमलमायेन मनसा महान्त पश्यन्दो दधति परमाह्लाद लहरी भवानि त्वं दासे मयि वितरदृष्टिं सकरुणा इति स्तोतुं वाञ्छन् कथयति भवानी त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्यपदवी मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदा त्वया हृत्वा वामम् वपुरपरितृप्तेन मनसा शरीरार्थं शम्भोरपरमपि शङ्गे हृतमभूल् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रम् कुडिलशशिचूडालमकुटं जगत्सूते धाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्नेतल् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिव तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेल्पूजा पूजा, पूजा तव चरणयोर्या विरचिता तथाहि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिताहेते शश्वन्मुकुळितकरोतं स मकुटाः विरिञ्जिपञ्जत्वं व्रजति हरिराप्नोति विरतिम् विनाशं कीनाशो भजति धनदो याति निधनं वितन्द्रि माहेन्द्री विततिरपि सम्मिलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्राविरचना गदिप्रादक्षिण्यक्रमणमशनाद्याहुदिविधि प्रणाम संवेशः सुखमखिलमात्मार्पणदृश सपर्यापर्यायस्तव भवतु यन्मे विलसितं सुधामप्यास्वाद्य प्रतिभयजरामृत्युहरिणीं विपद्यन्ते विश्वे विधिशतमघाद्यादिविशदः कराळं यल्क्ष्वेलं कबलिदवद कालकलना न शम्भोस्तन्मूलं तव जननी ताडङ्गमहिमा किरीडं वैरिञ्जं परिहरपुर कैडभद कढोरे कोडीरे स्खलसि जहिजंहारिमकुटं प्रनम्रेष्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयदे णिभिरणिमाद्याभिरभितो नि नि निषेव्ये नित्ये त्वामहमिति सदा भावयति य किमाश्चर्यं तस्य तृणयनसमृद्धिं तृणयतो महासंवर्ताग्निर्विरचयति जनविधिं चतुष्षष्ट्या तन्द्रैः सकलमदिसन्धाय भुवनं स्थित तत्तल्सिद्धिप्रसवपरतन्द्रैः पशुपतिः पुनस्त्वन्निर्बन्धादखिलपुरुषार्थैकघटनास्वतन्त्रं ते तन्द्रं क्षितितलम् आवातितरदिदम् शिवशक्तिः कामः क्षितिरधरवि शीतकिरणः स्मरो हंस शक्रस्तदनु च परामारहरय मीहृल्लेघाभिस्तिस्त्रिभिरवसानेषु घटिताः भज वर्णास्ते तव जननी नामावयवता स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिका भजन्ति त्वां छिन्दामणिगुणनिबद्धाक्षवलया शिवाग्नौ जुह्वन्द सुरभिघृतधाराहुतिशतेः शरीरं त्वं शम्भो शशिमिहिरवक्षोरुहयुगम् वात्मानं मन्ये भगवदि नवात्मानमनघम् अत शेष शेषीत्ययमुभयसाधारणतया स्थितसम्बन्धो वां समरसपरानन्दपरयोः <laughs> मनस्त्वं व्योमत्वं मरुदसि मरुल्सारधिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे वाज्ञा चक्रस्थं तपनशिकोडिद्युदिधरं परं शम्भुं वन्दे परिमिळितपार्श्वं परचिदा यमाराध्यन् भक्त्या रविशिशुशीनामविषये निरालोके लोके निवसति हि लोकभुवने विशुद्धौ ते शुद्धस्फटिगविशदं व्योमजनगं शिवं सेवे देवीमपि शिवसमानव्यवसितां ययोः कान्त्या यान्त्या शशिकिरणसारूप्यसरणेर् विधूतान्दर्ध्वान्त विलसति चकोरेव जगती समुन्मीलत् संवित् कमलमकरन्देकरसिकं भजेहं सद्वन्द्वं किमपि महतां मानसचरम् यदालापादष्टादशगुणितविद्या परिणति यदा दत्ते दोषाल् गुणमखिलमभ्यपयैव <ग्रीण> तव स्वाधिष्ठाने हुदवहमधिष्ठाय निरतं तमीडे संवर्तं जननी। महतीं तां च यदा लोके लोकान् दहदि महदि क्रोधकलिते दयार्द्रा या दृष्टिशिशिरमुपचारं रचयति तडि शक्त्या तिमिरपरिबन्धि स्फुरन्नारत्नाभरणपरिणध्येन्द्रधनुषं तव मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवा मूले सहस्र